ॐ नमो भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विहृतवक्त्राद्या पारिषद्या परशदं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। व्यासं वसिष्ठनप्तारं शक्ते पौत्रमगल्मषं पराशरात्मजं वन्दे शुकदादं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनाद् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। श्रीयुधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्दकं कमर्चन्दः प्राप्नुयुर्मानवा शुभम्। को धर्मः सर्वधर्माणां धर्मः परमो मदः किं जगन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन् नमस्यन् च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखादिको भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिगतमो मदः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापकम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप् तदा देवो भगवान् देवकीसुतः अमृतांशुद्भवो बीजं शक्तिर्देवकी नन्दनः त्रिसामाहृदयं तस्य शान्त्यर्थे विनियुज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतांशुद्भवो भानुरिति बीज देवकी नन्दन सृष्टैति शक्तिः उद्भवक्षोभणो देव इति परमो मन्त्रः शङ्खबृन्नन्दगी चक्रीति कीलकम् शाङ्गधन्वा गदाधर इत्यस्त्रम् रदाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामा सामगसामेति कवचम् आनन्दम् परब्रह्मेति योनिः ऋतुः सुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम्। श्री महाविष्णु प्रीत्यर्थे सहस्रनाम जपे विनियोगः ध्यानम्। क्षीरोदन्वत् प्रदेशे शुचिमणि विलसत् सैकते मौक्तिकान माला क्लुप्तास्तनस्तस्फटिकमणि निभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्त पीयूषवर्षैः आनन्दीन पुनीयादरिनलिन गदा शङ्गपाणिर्मुकुन्दः भूपादो यस्य नाभिर्वियदसुलनीलचन्द्रसूर्योच्चनेत्रे कर्णावाचा शिरौ दौर्मुखमभिदगनो यस्य वास्तेयमब्धिः अधस्तं यस्य विश्वं सुरनरकरकोकोकिगन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमेशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं नमः।
कौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेदं पुण्डरीकायदाक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सकारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमद्भुतश्याममायदाक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुं श्रीवत्साङ्गितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। ॐ नमो भगवते वासुदेवाय। ॐ विश्वस्मै नमः। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेदा प्रधानपुरुषेश्वरः नारसिंह वपु श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वशिवस्थाणुर्भूता निर्निधिरव्ययः संभवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो दादा विदादा दुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्तविष्टस्तविरो द्रुपक अग्राह्य शाश्वत कृष्णो लोकिताक्ष प्रदर्दनः प्रभूतस्त्रिक गुप्ताम पवित्रं मङ्गलं परम् ईशान प्राणद प्राणो श्रेष्ठ प्रच हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञ कृतिरात्मवान् सुरेश शरणं शर्मा विश्वरेदा प्रजापवः अगः संवत्सरो व्याल प्रत्ययः सर्वदर्शनः अजः सर्वेश्वर सिद्ध सिद्धि सर्वाधिरच्युतः वृषागपिरमेयात्मा सर्वयोग विनिसृतः वसुर्वसुमना सत्य समात्मा संनिधः समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिषुजिश्रवाः अमृतः शाश्वतस्थाणोर्वरारोहो महातपाः सर्वगः सर्वविद्भानो विश्वक्सेनो जनार्दनः वेदो वेदविदं व्यङ्गो वेदाङ्गो वेदवित् कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्ष कृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्दकतु फलको विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामन प्रांशुरमोघ शुचिरूर्जितः अदीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अदीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महादितिः अनिर्देश्य वपु श्रीमान् अमेयात्मा महाधृत् महेश्वासो महीभर्ता श्रीनिवासः सदाङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुवर्णो भुजगोत्तमः हिरण्यनाभः सुदभा पद्मनाभ प्रजापतिः अमृत्यु सर्वदृक्सिंह सन्दादा सन्धिमान् स्थिरः अजो दुर्मर्शनः शास्ता विश्रुतात्मा सुरारिका गुरुर्गुरु तमो धाम सत्य सत्य पराक्रमः निमिषो निमिषस्रग्वी वाजस्परिदुदारधीः अग्रणीर्ग्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृतात्मा संवृतः समर्थ गोवह्निरनिरोधरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदृक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधु जह्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्टकृच्छुचिः सिद्धार्थ सिद्ध संकल्प सिद्धिदः सिद्धि साधनः वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्त श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपा शिपिविष्टप्रकाशनः ओजस्तेजो दुदिधर प्रकाशात्मा प्रतापनः रुद्रस्पष्टाक्षरो मन्द्रचन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानु शशबिन्दुः सुरेश्वरः औषधं जगदस्सेतु सत्यधर्म पराक्रमः भूतभव्य भवन्नादः पवनः पावनो नलः
कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगाधिकृत्युगावर्तो नैकमायो महाशलः दृश्यो व्यक्तरूपश्च सहस्रजिदनन्दजित् इष्टो विशिष्टशिष्टेष्टा शिखण्डी नकुशो वृषका क्रोधका क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रदिदप्राणप्राणदो वासवानुजः अवानिन्दरधिष्ठान अप्रमेत्तप्रतिष्ठितः स्कन्दस्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौर्यर्जनेश्वरः अनुकूलः सदावर्तः पद्मी पद्मनिवेक्षणः पद्मनाभो अरविन्दाक्ष पद्मगर्भः शरीरः नर्दिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अधुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्चयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सगः महीधरो महाभागो वेगवानमिदाशनः उद्भवक्षोभणो देव श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थान संस्थान स्थानदो ध्रुवः परर्ति परमस्पष्टतुष्टः पुष्टः सुभेक्षणः रामो विरामो विरदो मार्गो नेयो नयो नयः वीरः शक्तिमदां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणद प्रणवः पृथुः हिरण्यगर्भो शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्ताणु प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तभिष्टो भूर्धर्मयूपो महामकः नक्षत्रनेमिर्नक्षत्रक्षमक्षामः समीहनः यज्ञ इज्यो मकेजज्ज क्रतुः सत्रं सदाङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृदः सुमुखः सूक्ष्मः सुगोगः सुगतः सुहृदम् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वावनः स्वविशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सरो वत्सी रत्नगर्भोदनेश्वरः धर्मकुद्धर्मकृद्धर्मी सतसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विदादा कृतलक्षणः गभस्तिनेमि सत्त्वस्था सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमभो मृतभः सोमः पुरुजित् पुरुषोत्तमः विनयोजय सत्यसन्धो दाशाकः सत्त्वदाम्पतिः जीवो विनयिता साक्षी मुकुन्दो मिदविक्रमः अम्बो निन्द्रनन्दात्मा महोन्दिशयोऽन्तकः अजो महार्घ स्वाभाव्यो जिदामित्र प्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्म त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपदिः त्रिपदृद्दशाध्यक्षो महाशृङ्गकृतान्तकृत महावराहो गोविन्द सुषेण कनकाङ्गदी गुह्यो गभीरो गगनो गुप्तचक्रगदाधरः वेदास्वाङ्को जितकृष्णो दृढः सङ्घर्षणच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुधन्वा खण्ड परशु दारुणो द्रविणपदः दिवस्फृट् सर्वदृक्व्यासो वाजस्परिदयो निजः त्रिसामा सामगः साम निर्वाणं भेषकं भिषग सन्न्यासकृच्छमशान्तो निष्ठा शान्तिपरायणम् शुभाङ्गः शान्तिदस्रष्टा कुमुदः कुबलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृतात्मा संक्षेप्ताक्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासा श्रीपति श्रीमदाम्बरः श्रीधर श्रीश श्रीनिवासा श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेया श्रीमालोकत्रयाश्रयः स्वक्षस्वङ्गशदानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिच्छिन्न संशयः उदीर्ण सर्वदक्षक्षूरनीश शाश्वत स्थिरः भूषयो भूषणो भूतिर्विशोगः शोगनाशनः अर्चिष्मानर्चित कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रत्युक्त्योमिद विक्रमः कालनेमिनिका वीर शौरी शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवः केशिकाकरिः कामदेव कामपाल कामी कान्तकृदागमः अनिर्देश्य वपो विष्णु वीरो नन्दो धनञ्जयः
ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्तनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजो महोरगः महाक्रतुर्महायज्वा महायज्ञो महाकविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोदारणप्रियः पूर्णपूरयिदा पुण्यः पुण्यकीर्तिनिरामयः मनोजवस्तीर्थकरो वसुरेधा वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः शूरसेनो यदु श्रेष्ठा सन्निवासस्यामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पका दर्पदो दृप्तो दुर्धरो तपराचितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः एको नैक सभाक किं यत्तत् पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गच्चङ्गदाङ्गदी वीरकाविशमशून्यो कृदाचीलचलञ्जलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधामेधजोधन्या सत्यमेधाधराधरः तेजो वृषोदुदिधरः सर्वशस्त्रं प्रदाम्बरः प्रग्रहो निग्रहो व्यङ्गो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिर्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्भेदविधेतपाद् समावर्तो निवृदात्मा दुर्जयो दुरिधिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गस्तुदन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्नराभः सुलोचनः अर्को वाजः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाक्रदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृताशु मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभ सुहृदश्चित्त चतुर्जिच्चतुर्तापनः नैग्रोदोदुम्बरश्वत्तः चाणूनान्द्रनिषूदनः सहस्राक्षी सप्तजिह्वा सप्तैदा सप्तवाहनः अमूर्तिरनको चिन्त्यो भयकृद्भयनाशनः अनुर्बृहत्किशस्थूलो गुणभिन्निर्गुणो महान् अधृतस्वधृतस्वास्यो प्राग्वंशो वंशवर्धनः भारभृत्कदिदो योगी योगीशः सर्वकामदः आश्रमश्रमणक्षामः सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दैमिदादवः अपराजितः सर्वसखो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रियार्कोर्कः प्रियकृत्प्रीतिवर्धनः विहाय सद्गतिर्ज्योति सुरुजुद्विदविद्बुभुः रविर्विरोचनः सूर्या सविदारविलोचनः अनन्दो हुतबुद्भोक्ता सुगदो नैगजोग्रजः अन्याभिर्नः सदामर्षि लोकाधिष्ठानमद्भुतः सनाट् सनाट् सनदमः कपिलः कपिरप्ययः स्वस्ति दस्वस्ति कृत्स्वस्ति स्वस्ति बुत्स्वस्ति दक्षिणः अरौद्रौ कुण्डली चक्री विक्रमूर्जितशासनः शब्दादिगा शब्दसखा शिशिरः शर्वरीकरः अक्रूरप्पेशलो दक्षो दक्षिणक्षमिणाम्बरः विद्वत्तमो वीदभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिका पुण्यो दुःस्वप्ननाशनः वीरकारक्षणः सन्दो जीवनपर्यवस्थितः अनन्दरूपो नन्दश्रीजितमन्युर्भयापकः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भुर्भुवो लक्ष्मी सुविरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो दाद पुष्पकाश प्रजागरः ऊर्ध्वगः सप्तदाचार प्राणद प्रणवपदः प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेगात्मा जन्म मृत्युजरादिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपरित्यज्ञो यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृत्यग्नि यज्ञभुक्यज्ञसाधनः यज्ञान्तकृत्य ह्यगुह्य अन्न अन्नाद एव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवगीनन्दन स्रष्टा क्षितीशः पावनाशनः शङ्खबृन्नन्दगी चक्री शाङ्गधन्वागदाधरः रदाङ्गपाणिरक्षोभ्यः सर्वप्रकरणायुधः सर्वप्रकरणायुध ओं नम इति वनमाली गदीशाङ्गी शङ्गी चक्री च नन्दगी श्रीमन्नारायणो विष्णुर्वासुदेवो अभिरिक्षतु वनमाली गदीशाङ्गी शङ्गी चक्री च नन्दगी श्रीमन्नारायणो विष्णुर्वासुदेवो अभिरिक्षतु वनमाली गदीशाङ्गी शङ्गी चक्री च नन्दगी श्रीमन्नारायणो विष्णुर्वासुदेवो अभिरिक्षतु
वासुदेवो अभिरिक्षतु ओं नम इदीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितं य इदं शृणुया नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमूत्रे हजमानवः वेदान्तगो ब्राह्मणः स्वक्षत्रियो विजयी भवेत् वैश्योधन समृद्धस्य क्षूत्रः सुखमुमाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजाति चाप्नुयात् प्रजाः भक्तिमान् यत् सदोदाय शुचिगद्गदमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं यादि प्राधान्यमेव च अजलां श्रेय प्राप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो दुतिमान् बलरूपगुणान्वितः रोगार्थो मुच्यते रोगा बन्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्तु मुच्येदावन्न आपदः दुर्गाणत्तितरत्याशु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा यादि ब्रह्म सनातनम् न वासुदेव भक्तानाम शुभं विद्यते क्वचित् जन्म मृत्युञ्जरा व्याधि भयं नैवोपजायते इमं स्तवमदीयाना श्रद्धा भक्तिसमन्वितः युज्येतात्मसुखक्षान्ति श्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौसचन्द्रार्कनक्षत्रं कं दिशो दुर्महोदधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वं सयक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धि सत्त्वं तेजोबलं धृतिः वासुदेवात्मनज्ञाहु क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारप्रतिमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि दातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तदा साङ्ख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेतत्सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रिलोक्यान् व्यापभूतात्मा भुक्ते विश्वभुगव्ययः इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं फडेते इच्छत्पुरुषः श्रेयः प्राप्नुं सुखानि च विश्वेश्वरमजं देवं जगदप्रभुमव्ययम् भजन्ति ये पुष्कराक्षं नदे यान्ति पराभवम् नदे यान्ति पराभव ओं नम इति श्री अर्जुन उवाच पद्मपत्र विशालाक्ष पद्मनाभसुरोत्तमा भक्तानामनरुक्तानां त्राता भव जनार्दनां श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशय ओं नम इति श्रीव्यास उवाच वासनाद्वासुदेवस्य वासिदं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते श्रीवासुदेव नमोऽस्तुते ओं नम इति श्रीपार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकं पठ्यते पण्डितैर्नित्यं स्तोतुमिच्छाम्यहं प्रभो श्री ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम नाम वरानन ओं नम इति श्री ब्रह्मोवाच नमोस्तनन्दाय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे नमः ओं नम इति श्री सञ्जय उवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवा नीतिर्मतिर्मम श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् परित्राणाय साधूनां विनाशायश्च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे अर्ता शिथिला च भीदा घोरेषु च व्याधिषो वर्तमानाः सत्कृत्य नारायण शब्दमात्रं विमुक्त दुःखा सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि
ഓം നമോ ഭഗവതേ വാസുദേവായ.